वेपतु श्लोक 23 वेपतु आराधित प्रियदानम पूर्वमुक्तम पुत्र मरणमेव भविष्यति च ज्ञातवती तदा स्मरन्त्या वर्तो आदेशम् तदा विशेष क्रुद्ध इति कश्यपवाक्यं श्रुत्वा अकस्मात् हृदये कम्पे जाते पुनः नाशमेव निश्चितवती इत्यर्थः। किञ्च निमित्तान्तरमपि जातमित्यस्तनात् असकृत् प्रशोषो इति इदं पुत्र नाशूचकमेव स्तनं दुग्धं तस्य पोषकं रुधिरं नाशकम् इति चकारा गदेयं तथैव वदति इति उक्तम्। एवं निमित्तम् एवं निमित्तं जाते विनष्टायामपि मायायां स्वस्मिनेव पौरुषे प्रतिहते यदि न अपगच्छेत् तदा भगवान् अकृष्टकर्म न मायते सूचनार्थं तस्य पुनरतिक्रममाह विनष्टा इति। विनष्टा तु स मायासु भूयसा आव्रज केशवम् रुषो उपगृह्यमाणो अमु ददर्शे अवस्थितं बहि सर्वे माया विनष्टा सांसेन यावत् पतिता इति ज्ञापयति सेतीति पूर्वं मुष्टिमारणेन यथा समागते भूयसा अपि तथैव समागत्य रोषेण भगवन् उपग्रहणं कृतवान् भूत्वा स्थानान्तरे नेष्यामीति च तदा सूक्ष्म भगवान् जातः तस्य हस्तां मध्ये विनिर्मुक्तो बहिरेव अवस्थित तदा तं निकटे स्थितं भगवन्तं दृष्टवान् इत्यः ददर्शे अवस्थितमिति तं मुष्टिविदिते तं मुष्टिविघ्नन्तं रजसौरेरधोक्षज करेण कर्णमूलेन अहन्यातं अष्टमरुत्पत्ति एवं अपि आरम्भयन्तं भगवन्तं पुनः मुष्टिभिः ताडयन् तथा बालको मातरं पितरं वा विशेषेण निघ्नन्तमिति तथा मारणे हेतु हेत्वान्तरमपि रजसौरेरिति वजपातादपि कठिनम् उद्वेगान् मारणं व्यावर्तयति अधोक्षजेति इन्द्रियजन्यं ज्ञानं कर्मं वा न भगवन्तं स्पृशति इति बहिर्मुखत्वात् मारणमिति भावः मारणं प्रकामः करेण कर्णमूले अह्नयति अग्रिपादकर सुदर्शन हननेन मुक्तिस्यादिति क्रियाशक्त्यानेन पुनर्भवच्च श्रुतितम् एतद्वदे प्रयोजनमः यथा अष्टमरुत्पत्ति वृत्तो हि तेजोऽपि अस्य आयुध्य सम्पत्तो गिलितवान् तन्मुदे पुनः प्राप्त अन्यथा अतिप्रवृद्धो लोकानेव आवृणयात् अतो लोकरक्षार्थं देवहितार्थं स्वस्य सेवकसिद्ध्यर्थं च हतवान् इत्यर्थः। तस्य हिरण्याक्षस्य अनन्तरं जातं स्वरूपम् अनुवर्णयति स आहत इति स आहतो विश्वसृजाम् अवज्ञा परिभ्रमान् गात उदस्तलोचनम् विकीर्ण वाङ्निशिरोरोः अपतत् यथा नगेन्द्रो लुलितो नभस्वता विश्वसृजा अवज्ञा आहतो अपत इति सम्बन्ध आईसद ननु भगवतः तस्य वदे क उपकार इत्याशङ्क्यमाः विश्वसृजेति सृष्ट्यार्थं तस्य वद इत्यर्थः सही रजोगुणाभिमानी निरज प्रतिबद्ध तिष्ठति ईशधनम चैतन्यमात्र निराकरणाय न तो रजस इममेव अर्थम ही शब्द उपपादयति तद मारणे रजः कार्यक्षमत्वात् यद्यपि रज एव तथा पृथक् कर्तुं शक्यते न मारणम् अपेक्षते तथापि प्रयत्नस्य तुल्यत्वात् हननमेव कृतं तदा अवज्ञयति मरणं भगवत उद्देश्यं न भवति इत्यर्थः परिभ्रमणं गातं यस्य करेण ताड़ितो उदस्थे लोचने यस्य ऊर्ध्वं निर्गते लोचने सही केवलं राजसो अपि बीजवशात् सत्वसायितो अपि भव सत्तेन उत्तरत्र उपकार प्रकृति न नाश अन्यथा रज प्रतिबंध स्यात् अतः प्रथमं रजसो विक्षेपमः परिभ्रमं गात्रयति लोचने तो सर्वं बीज जीवा भेद उभय वेदमिति लोचने इति द्विवचनम् परिभ्रमेण बहुधा रजस प्रवृद्धे बाह्याद्यनां विक्षेपणम् वर्णानाम् अस्मिन् कल्पे नाना प्रकारेण उत्पत्त्यार्थं बाहुः अंग्रयः शिरोरोहः च विकीर्णायेन विकीर्णयति क्रियाशक्ति गति जन्म विकीर्णम् यथा च इति विकल्पतया तस्य सर्व संस्काराः निवारितम्
अंतरिक्षे प्राणागता इति तस्याग्रे राक्षसत्वं भक्तत्वं च भूमौ तो प्राणा न गता इत्या व्यसुरत्पत इति तत्वा ते ज्ञापकं दृष्टान्तेन यथा नगेन्द्र इति राक्षसेत्वा यथा नभ स्वतः वायुना उन्मिलित पतन्ति इति मृतमणयति क्षिप्तो शयानमिति क्षिप्तो शयानं तं कुट्ठवर्चसं करालदष्टं परिदष्टच्छदम् अजादयो वीक्ष संसन्तो आगता अहो इमां को नु लभेत संस्थितम्। श्लोक 27। मृत्युग्रस्तो हि विवर्ण भवति अयं तु भगवता उपसंहरति न कुट्ठं वचोयस्य करालदष्टास्यति मरण समय यमस्य करालत्वाद् अग्रे राक्षसत्वम् अधरस्य लोभस्य स्नेहेन विदर्भाद्वान् मानुषत्वं च परितो विद्वानान् मरणानन्तरं लोभः अस्य मरणं सर्ववादेव सम्मतात्वेन च समीचीनमिति ज्ञापयितुं ब्रह्मादीनं स्तोत्रम्। फलस्य कर्म विरुद्धत्वात् हिरण्याक्षेन तादृशी गति प्राप्त इति आश्चर्यम् संस्थितं मृत्यं विरुद्धकर्ता नैवं प्राप्नोति को नु लभेदिति आश्चर्योक्तिः फल विरुद्ध तस्य कृति ब्रह्मैव निरूपितः न च एतत् फलं तादृशम् एवेति संक्रियम् किन्तु परम उत्कृष्ट योगस्यैव तत्फलम् इत्याह यम योगिनो इति यम योगिनो योग समाधिनं रहो ध्यायन्ति लिंगा सदसो मुमुक्षया तस्य ईश दैत्य ऋषभ पदा हतो मुखं प्रपश्यन्ति तम उत्सव ससर्ज यम भगवन्तं योगिनो जीत योगः योगनेव समाधिं प्राप्त एकान्ते तत ध्यायन्ति असत पाकृता लिंगात् समुदायात् मुमुक्षया अस्य वराहस्य मानस्यापि मूर्ति मार्गान्तर स्थौर्यपि चिंतिता समाधो मोक्षमुत्पादयति तत् साक्षात् भगवान् तस्यापि गतिदायी भक्तानाम् आश्रयभूत पादः अयं च स्वधर्मनिष्ठ इत्या दैत्यऋषभ किंच मरण काले ज्ञानं पूर्णम् अतो मुखं पश्यन् तम् उत्सृज्य ससर्ज तां सन्ततिमेव त्यक्तवान् इत्य ब्रह्मादेवापति तस्य फलं महान् आश्चर्यमिति एवमपि मरणे जन्मांतर संबंधे सति न विस्मयेन विस्मिता प्रत्याह एतो तो पार्षद अवश्य सापाद्याता वसद्गतिं पुनः कतिपय स्थानं प्रपश्य एते हि जन्मभि एताविति च तौ पूर्वोक्ते अस्यैव पार्षद इति च एवं फलं न आश्चर्यम् एवं भावयितुमः सापा आद्याता सद्गतिरिति तर्हि तदा निस्तारिति आकांक्षामः पुनः कतिपयरिति अनेन सह जन्मनां त्रैविध्यं संभावनायां बहुवचनं कर्मणां निर्गुणयत्वात् एवं तं श्रुत्वा भगवतो अनवगाह्य महात्मम् अवगत्य तं नमन्ति नमो नमः नमो नमस्ते अखिल यज्ञ तंतवे सीतो गृहीतम् अमल सत्तमूर्तये दृष्टा हतो अयं जगतां वरुन्दं साधयतीति भगवतो बहुकार्यं निरूपयन्ति ततः प्रथमं सृष्ट्यर्थं यज्ञ आविर्भावो निरूपते अन्यथा कदाचित् केचन यज्ञा केचादि आविर्भूता भवन्ति अतः तो सर्व एव आविर्भाविता तदाहो अखिल यज्ञ तंतव इति अखिला ये यज्ञ तंतवो यज्ञ संस्था तद्रूपो भवान् किंच रक्षा भगवतो धर्म साक्षात् विशेषाकारेण तदपि अनेन रूपेण सिद्धमित्याह स्थित्यार्थं गृहीतामला सत्त्वमूर्तेन अमलं गुणान्तर संबन्धनं धर्मग्लानिरपि निवर्तिता इत्यादिष्टा हतो अयमिति परमं भाग्येन अयं हत धर्मो हि भाग्यं धर्मस्य पोषकम् एतद्वदे धर्मरक्षायां बीजमः जगत ताम आम तुरंदामिति अरुमर्मः देव भक्ति रक्षा अनेन सिद्ध इत्या तत्पाद भक्ति वयं देवा ईशेति संबोधनं सर्वत्र सामर्थ्य बोधकम् एकस्यैव सामर्थ्यस्य तत्त्व बोधकं वा निवृत्ता सुखिता हिरण्यकशिपो उद्धृता भावत उपस्थित दुःखा नाशाद्वा एवं भगवान अवतारं कृत्वा तदुपसंहारं चकारातः एवमिति एवं हिरण्याक्षः स विक्रमं स सदा इत्वा हरिरादिशुकर जगाम लोकं स्वमन्न अखिन्नन्तो उत्सवं सम ईक्षित पुष्कर आविष्ट आदिरादि
असह्य विक्रमम हिरण्याक्षम सम्यक साधित्वा स्वलोकम जगामेति समुद्र असह्य विक्रमेति तद्गतो दोषो मारणेतु हरिरिति तस्य तदा कर्णे सधर्म हेतु आदि सुकरिति शीघ्रम तिरोभावित आदि पदम च अलौकिक परम तेन तस्य दोषभाव स्वमिति आवश्यकम तदपि अत्रापि स्थिति कीर्ति जनिका भवति तथापि अखंडितो उत्सव लोको वैकुंठाख्य उत्सव हर्ष हेतु न कदापि खंडिता भवन्ति इति अवतार कार्य समाप्ति सूचयति पुष्कर आविष्ट आदि भी कमल आसनम ब्रह्मादि भी सम्यक स्तुतः एवं वराचरितम उक्त्वा तस्य चरित्रान्तरमपि एवं भविष्यत्याशंक्याः मयेति मया यथा अनुक्तमापि ते हरे कुत अवतारस्य सुमुत्र चेष्टितम् तथा हिरण्याक्ष उदार विक्रम मामुदे किरणम निराकृत 32 श्लोक अस्तु वा मा वा यावत् यथा अनुक्तम् गुरु परंपरया प्राप्तम अस्मत् गुरुना यथा उक्तम तथा ते तुभ्यम अवादि आवश्यक करणे हेतु हरिरिति कुत अवतारस्येति गुरुनामपि ज्ञाने हेतु सुमित्रेति समुद्रम गुह्य कथनात् सोष्टो मित्रमिति तथा अहम तथेति नात्र गोप्यमिति सम्यक कथने हेतु परंपरया अंधत्वं वारयति तथा हिरण्याक्ष इति उदारो विक्रमस्य सर्वेषां गायकानां सर्वेषु वीरेषु कीर्ति तेभ्य स्वसामर्थ्यात् सर्वं प्रयच्छति इति महामृदे लौकिक संग्रामे हिरण्याक्ष कृते सति किरणवत् काष्ठपुत्रिकावत् निराकृत तथा भगवता कृतं तथा अस्मद् गुरुर्भिः उक्तं तथैव मया उक्तमिति अर्थः अस्य चरितस्य त्रिविधं फलमाह एतद् द्रष्टुम् अन्यद्रष्टुम् अद्रष्टं च सर्वे द्वाभ्याम् एकैकम् ततः प्रथमं तस्य कथायां सुतायां विदुर्दष्टमः द्वयेन इति कथनाम् उपपादनाभ्याम् इति कौशारवाख्यातम् आश्रित्य भगवत् कथां क्षत्र आनन्दं परम लेभे महाभागवतो तथा प्रथमं कथायां सुतायां तस्य किं जातम् इत्याकांक्षमः इति अमुना प्रकारेण कुशारो पुत्र कौशारवो मैत्रेयः पितॄणाम्ना निर्देश कथने विश्वासात् भगवत् कथामिति कथयापि षड्गुणा निरूपिता क्षत्रेति विचक्षणः मोहकलीलां परित्यज्य मुख्यलीला ग्रहणार्थमुक्त परमानन्दं कथायामेव विद्यमानं श्रोतु विशेष अभिव्यक्तं लेभे तथा हेतु भागवते सौनकादीनां तथा स्वभावात् बाधितार्थत्वमाशंक्य निराकृति हे द्विजायति वेदोक्त कर्म आदि भारतवत्वात् तत्स्फूर्ति इति भाव अतएव तदुपपादयति अन्येषां पुण्यश्लोकानाम् उदाम यशसां सताम् उपसृत्य भविन्मोद शिवस्य अंकं किं पुनः अन्येषामिति पुण्यश्लोका कीर्तियेषां नलादीनां च कीर्ति यशसो पूर्वं वैलक्षणमुक्तम् सदाचारं पराक्रमं कृतं वैदिक लौकिक वेदेन भिन्नम् उभयभक्तेन सत्वं प्रमोदेवातयं हित उपालुत्पादय सद्धर्म अंतःकरण उत्कर्ष हेतव बहुधा आवर्तितं सत्कर्म सानुभावं सत पुण्यकीर्तित्व आपद्यते उदाम यशो येषाम् अव्याहृत पराक्रम जन्यमित्यर्थ तेषां कथाम् उपसृत्य मोदं श्रवणः सुखं भवेत् शिवसाङ्कपदेन सहचार सर्वगुणाच्च निर्मित लक्ष्मीस्थानत्वात् तदपि अंग्रम चिह्नमेव एतादृशानपि चिह्नानि बहूनि इति कमतिज्ञायेन उक्तम् तथा चरित्रान्तरं संवादार्थं तथा विदमः यो गजेन्द्रमिति द्राव्यं स्वरूपफलभेदेन तथा स्वरूपमः यो गजेन्द्रमिति यो गजेन्द्रं जसग्रस्तं ध्यायन्तं चरणाम्बुजं कोशन्तीनां करुणीनां कुच्छतो अमोच यद्ध्रुवधृतम् यो हरिः जसग्रस्तं नखधृतं धरणेन निमग्नं वा कुच्छतो अमोचयत् मोचने तु ध्यायन्तं